मन्त्रगर्भदत्तात्रेयाष्टोत्तरशतनामस्तोत्रम् ओङ्कारतत्त्वरूपाय दिव्यज्ञानात्मने नमः नभोतीतमहाधाम्न ऐन्द्रिद्या ओजसे नवः नष्टमत्सरगम्याय गम्याचारात्मवर्त्मने मोचितामेत्यकृतये रम्बीजश्राणितश्रिये मोहादिविभ्रमान्ताय महुकाय धराय च क्लीं बीजवरजापिने भवहेतुविनाशाय राजश्चोणाधराय च चा, गतिप्रकम्पिताण्डाय चारुव्यहतबाहवे गतगर्वप्रियायास्तु यमादियतश्चेतसे उचिताजातवश्याय मुण्डिने अनुसूयवे वदद्वरेण्यवाग् विस्पृष्टविविधात्मने तपोधनप्रसन्नायै चापतिस्तुतकीर्तये तेजोमन्यन्तरङ्गाय विद्मरसत्मविहापने आन्तरस्थानसंस्थाय ऐश्वर्यश्रौतगीर्तये वातादिभययुग्भाव एतवे हेतुभेतवे जगदात्मात्मभूताय विद्विषक्षघातिनि सुरवर्गोद्धृतेभृत्य असुरावासभेदिने नेत्रे च नयनाक्षिणेचि चेतनाय महात्मने देवादिदेवदेवाय देवा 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 वसुधासुरपालिने राजिनामग्रगण्याय द्राम्बीजपतुष्टये वासनावनतावाय धूलियुग्देहमालिने इति संन्यासिगतये दत्तात्रेयेति समुविदे यसन्यासभुषेजाय तारकावासगामिने महाजवाश्रुरूपायात्तराय विरूपिणे नराय धीप्रदीपाय यशस्वी यशसे नमः हारिणे चोज्ज्वलाङ्गाय क्रैस्तनूजाय सम्भवे मोचितामरसङ्घाय धीमतां धीरकाय च बलिष्टविप्रलभ्याय यागहोमप्रियाय च भजन्मही मविख्यात्रे वरारिमहिमच्छिदे लाभाय मुण्डिपूज्याय यमिने हेममालिने गतोपाधिव्याधये च हिरण्याहितकान्तये यतीन्द्रचर्यां दधते नरभावौषधाय च वरिष्ठयोगिपूज्याय तन्तुसन्तन्वते नमः सुतीर्थाय महश्रिये षट्कराय च तेजोमयोत्तमाङ्गाय नोदनानोद्यकर्मणे हान्याप्तिमितिविज्ञात्र ॐकारितसुभक्तये रुक्षुं मनःखेदहृते दर्शनाविषयात्मने प्राङ्कवाततवस्त्राय नरतत्वप्रकाशिने द्रावितप्रणतघायात्तः स्वविष्णुः स्वराशये प्राचन्त्यायैकरूपाय महस्ताय वसुबन्धवे यतये चोदनातीतप्रचारप्रभवे नमः मानरोषविहीनाय शिष्यसंसिद्धिकारिणे गङ्गे पादविहीनाय चोदनाचोदितात्मने यवीयसे लर्कधुक्क वारिणि खण्डितात्मने ह्रीं बीजायार्जुनज्येष्ठाय दर्शनादर्शितात्मने नतिसन्तुष्टचित्ताय गतिने ब्रह्मचारिणे इत्येषत्स तवो वृत्तो याद्गन्धे यात्प्रजापिने मस्करीषो मनुस्यूतः परब्रह्म पदप्रदः इति श्रीवासुदेवानन्दसरस्वतीविरचितं मन्त्रकर्पश्रीदत्तात्रेय अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्